ओम सहस्रारे महाचक्रे कर्पूर धवले गुरुहो पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसितांगो मां दिशिरच्छतु सर्वदा अग्नेयां चरुरुहु पातु दक्षिणे चंड भैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात सुरेश्वरः भीषणो भैरवः पातु उतरश्याम तु सर्वदा संहार भैरवः पाय दीशान्यां च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नंदको विभुः साद्यो जातस्तु मां पायात सर्वतो देवसेवितः रामदेवो वनान्ते च वने घोरस्थतावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकनी पुत्रकः पातु पुत्रान्मे सर्वतः प्रभो हाकनी पुत्रकः पातु दारस्तुलाकनी सुतः पातु साकिनिका पुत्रः सैन्यं वै काल भैरवः मालनी पुत्रकः पातु पशून् स्वान् गंजास्थता महाकालोवतु क्षेत्रम् श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रियः पातु भैरवो नित संपदा।